गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय नमः। ॐ गृणी सूर्यादित्याः नमः। ॐ ह्रां ह्रीं सः सूर्याय